श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डम् षट्चत्वारिंशः सर्गः। लक्ष्मण गमनेन लब्धावकाशो धृतकाशाय वासा रावणः सीतांतिकं प्राप। सौन्दर्यं प्रशस्य वनागमन कारणं पृच्छन्तम् एनम् अतिथिमन्वाना सा पाद्यादिभिः अभ्यर्चयति। तया परुषमुक्तस्तु कुपितो राघवानुजः सविकाङ्क्षं भृशं रामं प्रतस्तेन चिरादिव। तदा साध्य दशग्रीवः क्षिप्रमन्तरमास्थितः अभिच्छक्राम वैदेहीं परिव्राजकरूपदृक्। मृक्ष्णकाशाय संवीतः शिकी छत्री उपानहि वामे छां सेव सज्जा यात शुभे यष्टिकमण्डलु परिव्रजकरूपेण वैदेही मन्ववर्तत। तामास सादाति बलो भ्रातृभ्यां रहितां वने रहितां सर्यचन्द्रा सूर्यचन्द्राभ्यां संध्यामिव महत्तमः। तामपश्यत् ततो बालां राजपुत्रीं यशस्विनीं रोहिणीं शिशिनाहीनां ग्रहवद्दृशदारुणः। तमुग्रं पापकर्माणं जनस्थानगता द्रुमाः सन्दृश्य न प्रकम्पन्ते न प्रवाति च मारुतः। शीघ्रश्रोता शतं दृष्ट्वा वीक्षन्तं रक्तलोचनम् स्तिमितं गन्तुमारेभे भयाद् गोदावरी नदी। रामस्य त्वन्तरं प्रेत्सुर् दशग्रीवस्तदन्तरे उपतस्ते च वैदेहीं भिक्षुरूपेण रावणः। अभव्यो भव्यरूपेण भर्तारमनुशोचतीम् अभ्यवर्तत वैदेहीं चित्रामिव शनैश्वरः। सहसा भव्यरूपेण तृणैः कूपैवावृतः अतिष्ठत् प्रेक्ष्य वैदेहीं रामपत्नीं यशस्विनीं। तिष्ठन् सम्प्रेक्ष्य च तदा पत्नीं रामस्य रावणः। शुभं रुचिरदन्तोष्टिं पूर्णचन्दनिबाननाम् आसीनां पर्णशालायां बाष्पशोकाभिपीडितां सतां पद्मपलाशाक्षीं पीतकौशे कौशेयवासिनीम् अभ्यगच्छत वैदेहीं हृष्टचेता निशाचरः। दृष्ट्वा कामशराविद्धो ब्रह्मघोषमुदीरयन् अब्रवीत् प्रश्रितं वाक्यं रहिते राक्षसाधिपः। तामुत्तमां त्रिलोकानां पद्महीनामिव श्रियं विभ्राजमानां वपुषा रावणः प्रशशंसः। रौप्यकाञ्चन पर्णाभे पीतकौशेयवासिनी कमलानां शुभां मालां पद्मिनीव च बिभ्रति। श्रीकीर्तिशुभा लक्ष्मीरस् अप्सरा वा शुभानने भूतिर्वा त्वं वरारोहे रतिर्वा स्वैरचारिणी। सता शिखरिणः स्निग्धा पाण्डुगां पाण्डुरादश नास्तव विशाले विमले नेत्रे रक्तान्ते कृष्णतारके। विशालं गगनं पीनं मूरु करिकरोपमो पतावुपाचितौ वृत्तौ संहतौ संप्रगल्पितौ पीनोन्नतमुखौ कान्तौ स्निग्धतालपलोपमौ मणिप्रवेकाभरणौ रुचिरौ तौ पयोधरौ। चारुस्मिते चारुदति चारुनेत्रे विलासिनि मनोहरसि मे रामे नदीकूलमिवाम्बसा। करान्तमिदमद्यासि सुकेशे संहतस्तनि नैव देवी न गन्धर्वी न यक्षी न च किन्नरी।
नैवं रूपासया नारी मया नारी दृष्टपूर्वा महीतले रूपमज्ञं च लोकेषु सौकुमार्यं वयश्चते इह वासश्च कांतारे चित्तमुन्मातयन्ति मे सा प्रतिक्राम भद्रं तेन त्वं वस्तुमिहार्हसि इहार्हसे राक्षसानां वयं वासो घोराणां कामरूपिणां प्रासादाग्राणि रम्याणि नगरोपवनानि च सम्पन्नानि सुगन्धीनि युक्तान्याचरितुं त्वया वरं माल्यं वरं गन्धं वरं वस्त्रं च शोभने भर्तारं च वरं मन्ये त्वद्युक्तम् त्वद्युक्तमसि ते क्षणे का त्वं भवसि रुद्राणां मरुतां वा शुचिस्मिते वसूनां वा वरारोहे देवता प्रतिभासि मे नेह गच्छन्ति गन्धर्वा न देवा न च किन्नराः राक्षसानामयं वासः कथं तु त्वमिहागता इह शाका मृगा सिंहा द्वीपिव्या याग्रमृगावृकाः वृक्षास्तरक्षवः खड्गाः कथं तेभ्यो न बिभ्यसे मदान्वितानां घोराणां कुञ्चराणां तरस्विनां कथमेका महारण्येन बिभेषीवरानने कासिकस्य कुतश्च त्वं किन्निमित्तं च दण्डकान् एकाचरसि कल्याणि घोरान् राक्षससेवितान् इति प्रशस्ता वैदेही रावणेन महात्मना द्विजातिवेषेण हि तं दृष्ट्वा रावणमागतं सर्वैरतिथिसत्कारैः पूजयामास मैथिली उपानीयासनं पूर्वं पाद्येनाभिनिमन्त्र्य च अब्रवीत् सिद्धमित्येव तदा तं सौम्यदर्शनं द्विजातिवेषेण समीक्ष्य मैथिली समागतं पात्रकुसुम्बधारिणम् अशक्यम् द्विजातिवेषेण समीक्ष्य मैथिली समागतं पात्रकुसुम्बधारिणम् अशक्यमुद्देष्टुम् उपायदर्शनान् नयन् मन्त्रय ब्राह्मणवत्तदागतम् इयं वृषि ब्राह्मणा काममास्यतामिदं च पाद्यं प्रतिगृह्यतामिति इदं च सिद्धं वनजातमुत्तमं त्वदर्थमव्यग्रमिहोपमुभुज्यतां निमन्त्रयामानः प्रतिपूर्णभाषिणीं नरेन्द्रपत्नीं प्रसमीक्ष्य मैथिलीं प्रसह्य तस्याहरणे दृढं मनः समर्पयामास वधाय रावणः ततः सुवेशं मृगयागतं पतिं प्रतीक्षमाणा सह लक्ष्मणं तदा निरीक्षमाणा हरितं ददर्श तन्महद्वनं नैव तु रामलक्ष्मणौ इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे षट्चत्वारिंशः सर्गः।